ध्यानस्थिते नमः। ॐ हरार्चितायै नमः। ॐ चन्दनलेपितायै नमः। ॐ किस्कार्चितायै नमः। ॐ किस्करनेत्रायै नमः। ॐ प्रकृते नमः। ॐ पावनायै नमः। ॐ व्योममार्गायै नमः। ॐ वाममार्गनाशिन्यै नमः। ॐ ज्ञानपूर्णे नमः। ॐ ब्रह्मचारिण्यै नमः। ॐ भ्रामर्यै नमः। ॐ गानविलोलायै नमः। ॐ गीतप्रियायै नमः। ॐ शङ्करार्चितायै नमः। ॐ ज्ञानसमुद्रिणे नमः। ॐ देवेन्द्रादिसुरवन्दितायै नमः। ॐ कश्यपादिमुनिवन्दितायै नमः। ॐ वैरागिण्यै नमः। ॐ हिरण्यवर्णायै नमः। ॐ हिरण्यरेतसे नमः। ॐ सूर्यकोटिकिरणायै नमः। ॐ सुजनपोषिण्यै नमः। ॐ अष्टभुजायै नमः। ॐ अष्टैश्वर्यै नमः। ॐ विशालहस्ते नमः। ॐ नवनिधिकैश्वर्यै नमः। ॐ नवदुर्गायै नमः। ॐ नवरूपिण्यै नमः। ॐ दशभुजान्त्रिलोचनायै नमः। ॐ ओङ्कारप्रियायै नमः। ॐ राजराजेश्वर्यै नमः। ॐ अज्ञाननिवारिण्यै नमः। ॐ गन्धर्वसंसेवितायै नमः। ॐ हंसकीरवाण्यै नमः। ॐ ललितायै नमः। ॐ लोकललितायै नमः। ॐ भक्ताभीष्टदायिन्यै नमः। ॐ रक्तनेत्रे नमः। ॐ मृत्युरूपिण्यै नमः। ॐ मृत्युदूरिण्यै नमः। ॐ अपमृत्युनिवारिण्यै नमः। ॐ स्तोत्रप्रियायै नमः। ॐ स्थूलरूपायै नमः। ॐ सूक्ष्मरूपायै नमः। ॐ पृथ्वीधारिण्यै नमः। ॐ नवग्रहपालिन्यै नमः। ॐ नवधान्यप्रियायै नमः। ॐ परब्रह्मणे नमः। ॐ भगवते नमः। ॐ भागवतप्रियायै नमः। ॐ मन्त्रमूर्तिने नमः। ॐ कलशरूपिण्यै नमः। ॐ प्रतिमारूपिण्यै नमः। ॐ मन्दरार्चितायै नमः। ॐ बकुलार्चितायै नमः। ॐ चम्पकप्रियायै नमः। ॐ मल्लिकामालिन्यै नमः। ॐ उग्ररूपिण्यै नमः। ॐ उग्रवदनायै नमः। ॐ ऊर्जितफलप्रदायै नमः। ॐ बिल्वप्रियायै नमः। ॐ रुण्डमालिन्यै नमः। ॐ घोरत्रियायै नमः। ॐ अघोरायै नमः। ॐ यज्ञप्रियायै नमः। ॐ यज्ञरूपिण्यै नमः। ॐ यज्ञफलप्रदे नमः। ॐ संज्ञायै नमः। ॐ अमृतायै नमः। ॐ आनन्ददायिन्यै नमः। ॐ सहनायै नमः। ॐ सुकोमालायै नमः। ॐ वल्लिकप्रियायै नमः। ॐ नागकुलोद्धारायै नमः। ॐ दुष्टशिक्षणायै नमः। ॐ शिष्टरक्षणधुरन्धरायै नमः। ॐ सुप्तलोचनायै नमः। ॐ शक्तिपीठवल्लभायै नमः। ॐ शक्तिपीठपूजितायै नमः। ॐ धर्मपालनायै नमः। ॐ धर्मकार्यायै नमः। ॐ भक्तजनलोलुपायै नमः। ॐ ज्योतिर्मयायै नमः। ॐ अग्न्यै नमः। ॐ निर्विकारायै नमः। ॐ निर्वादायै नमः। ॐ निर्जनस्थलवासितायै नमः। ॐ निर्वाणायै नमः। ॐ निजगुणसम्पन्ने नमः। ॐ चण्डियै नमः। ॐ चण्डिकेश्वरै नमः। ॐ चण्डिकयागप्रीतये नमः। ॐ चण्डिकायै नमः। ॐ विश्वरूपिण्यै नमः। ॐ विराटरूपिण्यै नमः। ॐ मङ्गलाधिष्ठात्र्यै नमः। ॐ नृपपूजितायै नमः। ॐ उदकोद्भवायै नमः। ॐ व्योमायै नमः। ॐ योगिन्यै नमः। ॐ योगमायै नमः। ॐ योगमार्गायै नमः। ॐ योगमार्गप्रसादिन्यै नमः। ॐ योगप्रियायै नमः। ॐ नमस्कारप्रीतये नमः। ॐ चलनायै नमः। ॐ अकळङ्कचरितायै नमः। ॐ जाजिपुन्नगपुष्पार्चितायै नमः। ॐ किस्कालङ्कृते नमः। ॐ किस्कारभूषिते नमः। ॐ कुङ्कुमलेपिते नमः। ॐ वीर्यवर्धिन्यै नमः। ॐ वीर्यायै नमः। ॐ क्षिप्रवाहनायै नमः। ॐ सञ्जीविन्यै नमः। ॐ वल्यै नमः। ॐ ज्योतिषे नमः। ॐ ज्योतिष्यमार्गे नमः। ॐ ज्योतिप्रकाशिन्यै नमः। ॐ भूतभविष्यदर्शिन्यै नमः। ॐ दृग्गोचर्यै नमः। ॐ ईश्वर्यै नमः। ॐ विघ्नभग्नायै नमः। ॐ विघ्नहन्तायै नमः। ॐ लग्नपालिन्यै नमः। ॐ भारतीयै नमः। ॐ दारिद्र्यध्वंसिन्यै नमः। ॐ धनधान्यकर्यै नमः। ॐ त्रिकालज्ञानसम्पन्नायै नमः। ॐ कृष्णवर्णायै नमः। ॐ कलाराध्यायै नमः। ॐ कलाप्रियायै नमः। ॐ सुगन्धिन्यै नमः। ॐ विश्वाश्रयायै नमः। ॐ शुभप्रदायै नमः। ॐ संसारार्णायै नमः। ॐ परमानन्दजनन्यै नमः। ॐ परागायै नमः। ॐ गर्भवारिध्यै नमः। ॐ शुभलक्षणसम्पन्नायै नमः। ॐ रतिप्रियायै नमः। ॐ जप्यायै नमः। ॐ त्रिकालध्येयरूपिण्यै नमः। ॐ पञ्चशीर्षायै नमः। ॐ पञ्चमुखिये नमः। ॐ जगन्मात्रे नमः। ॐ सतीशार्चितायै नमः। ॐ शान्तायै नमः। ॐ शान्तिदायिन्यै नमः। ॐ मुक्तिप्रसादिन्यै नमः। ॐ षट्कुक्षिन्यै नमः। ॐ दोषनिवारणायै नमः। ॐ मनोन्मनै नमः। ॐ शशिप्रभायै नमः। ॐ आद्यन्तरहिते नमः। ॐ आदिशक्त्यै नमः। ॐ गोबुहितायै नमः। ॐ गोबुहिरण्यदायै नमः। ॐ रम्यायै नमः। ॐ श्रीपदायै नमः। ॐ सौन्दर्यै नमः। ॐ सङ्कटनाशनायै नमः। ॐ भक्तिमुक्तिफलप्रदायै नमः। ॐ मङ्गललायै नमः। ॐ वरदभयहस्तायै नमः। ॐ दीप्तायै नमः। ॐ दिगम्बरायै नमः। ॐ धनायै नमः। ॐ नानालङ्कारभूषितायै नमः। ॐ एकरूपायै नमः। ॐ चिद्रूपायै नमः। ॐ अनेकरूपायै नमः। ॐ हसन्मुखायै नमः। ॐ मन्दस्मितवदने नमः। ॐ नवमणिकिरीटधारिण्यै नमः। ॐ वज्रमणिहारे नमः। ॐ अरिनिवारणै नमः। ॐ मूलप्रकृते नमः। ॐ सनातने नमः। ॐ नित्यानित्यविवेचने नमः। ॐ शोकनाशिन्ये नमः। ॐ मोहविनाशिन्ये नमः। ॐ सौभाग्यप्रदे नमः। ॐ साधुसज्जनपरिपालकायै नमः। ॐ परमपावनायै नमः। ॐ प्रज्वलिनै नमः। ॐ तपोसिद्धे नमः। ॐ तपोलोकायै नमः। ॐ विदेहमुक्तिकैवल्यायै नमः। ॐ शाश्वतायै नमः। ॐ श्रद्धाभक्तिप्रदाने नमः। ॐ विभूत्यै नमः। ॐ आविर्भूत्यै नमः। ॐ श्रीयै नमः। ॐ गौरायै नमः। ॐ श्वेताम्बरधरे नमः। ॐ श्वेतवर्णे नमः। ॐ कामधेनुकल्पवृक्षायै नमः। ॐ सर्वार्थदात्रे नमः। ॐ पूर्णायै नमः। ॐ अपूर्णगोचरायै नमः। ॐ मार्ताण्डनयनायै नमः। ॐ श्रेष्ठधर्मायै नमः। ॐ श्रेष्ठायै नमः। ॐ आत्मवन्दितायै नमः। ॐ कपालहस्तायै नमः। ॐ छिन्नमस्तायै नमः। ॐ स्वरुधिरपानायै नमः। ॐ अनर्घायै नमः। ॐ पुण्यदायै नमः। ॐ पुण्यरूपिण्यै नमः। ॐ पापकूपविनाशिन्यै नमः। ॐ शुभवार्तायै नमः। ॐ मृडान्यै नमः। ॐ विशारदायै नमः। ॐ विद्यादात्रै नमः। ॐ त्रिलोक्यै नमः। ॐ अष्टदशाशक्तिपीठवासिन्यै नमः। ॐ श्रीशक्तिपीठविलासिन्यै नमः। ॐ रात्रिसञ्चारिण्यै नमः। ॐ नूपुरनादसंयुतायै नमः। ॐ घण्टानादप्रियायै नमः। ॐ चित्तचञ्चलनाशनायै नमः। ॐ सर्वज्ञायै नमः। ॐ चित्राङ्ग्यै नमः। ॐ विचित्राङ्ग्यै नमः। ॐ षोडशकलायै नमः। ॐ चतुर्दशाविद्यायै नमः। ॐ सर्वविद्यायै नमः। ॐ स्वदायै नमः। ॐ जलाञ्जलिसन्तुष्टायै नमः। ॐ अञ्जलिप्रियायै नमः। ॐ सुधासंस्थायै नमः। ॐ शुद्धवस्त्रायै नमः। ॐ शुद्धचरितायै नमः।